अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। तत्र ह्यः भगवदाराधनविधौ षडङ्गन्यासः आलोकितः। एवञ्च तालत्रयं कृत्वा वायुमन्त्रेण तूर्यादि मंगलवाद्य घोषैः सह कवाटस्य उद्घाटनं करोति अर्चकः। कृत्वा अन्तः प्रविशति। अन्तः यदा प्रविशति तदानीमेव झटिति भगवन्तं स्तौति। गानेन भगवतः स्तुतिः। तत्र देवगानम्। अतः अतिपताय, मित्रपताय, क्षत्रपताय, धनपताय, शुभपताय इत्येवं रूपेण। वस्तुतः पतिः इत्येव तत्र, परन्तु तस्य गाने एवं रूपेण भवति। अतिपताय, मित्रपताय, क्षत्रपताय, धनपताय, शुभपताय इत्येवं रूपेण देवगानं देवव्रतसाम इत्येवं रूपेण एतस्य कृते नाम। यद्यपि सामगाः एव साम्ना गानं कुर्वन्ति, परन्तु अर्चकः भगवतः सन्निधिं येष्यति। यतः एषः तादृशान् सामगानान्नपि किञ्चिदिव अधीत्य अपेक्षितानेव मन्त्रान् अधीत्य भगवतः पुरतः मन्त्रपुष्पादिरूपेण अर्पयति। तद्वदत्रापि स्वतः एष एव गायति। कदाचित् कुत्रचित् सामगानां व्यवस्था वर्तते चेत् सामवेदिनां, तदानीं ते एव आगत्य गायन्ति। वाद्यनृत्यघोषादिभिः इत्येवं रूपेण उक्तत्वात् मङ्गलवाद्यादिकमपि भवति। कुत्रचित् सङ्गीतवाद्यादिकमपि भवति। अन्यत्र कुत्रचित् वीणावादनमपि भवति। यथा श्रीरङ्गक्षेत्रे भगवतः उत्थानात् प्राक् गर्भद्वारस्य पुरतः उपविश्य ते वीणावादनकुशलाः परम्परायाम् आगताः परमपुरुषस्य सन्निधौ तादृशं गानं कुर्वन्ति, वीणावादनं कुर्वन्ति। तद्वद् यथा सौकर्यं तदनुगुणत्वेन रूपेण कर्तुं शक्यते इदानीन्तनकालदृष्ट्या। अथवा कदाचित् न भवति चेत् तत्तादृशं ध्वनिमुद्रणादिकम् उपयुज्य तदाधारेणापि भगवतः उत्थापनादिकं कर्तुमर्हति, गानादिकं गापयितुमर्हति इति वक्तुं शक्यते। एवञ्च अन्तः प्रविशति। प्रवेशः अपि दक्षिणाङ्घ्रिणा। यतोहि भगवतः सन्निधिं प्रविशति खलु, अतः दक्षिणाङ्घ्रिणा एव प्रवेशः भवेत्। तत्रापि भगवतः गर्भगेहस्य दक्षिणभागात् द्वितीये भागे गच्छेत्। एवञ्च कोऽर्थः? द्वारस्य भागत्रयं कृत्वा तत्र द्वितीये भागे अथवा प्रथमभागे एषः अन्तः प्रविशेत्। मध्ये प्रवेशः न कार्यः। सः दक्षिण पार्श्वे सः दक्षिणाङ्घ्रिणा प्रविशेत्। यथा गृहप्रवेशादिकं भवति चेत्
सर्वत्रापि पुरोहिताः वदन्त्येव खलु दक्षिणाङ्घ्रिणा प्रवेशः भवेत्। प्रथमप्रवेशः दक्षिणाङ्घ्रिणा भवेत्। एवं प्रत्यहं प्रवेशः अतः दक्षिणाङ्घ्रिणा भवेत्। प्रविश्य भगवतः वन्दनं कुर्यात् सर्वप्रथमं। नाम आपादतलं परमपुरुषस्य दर्शनं कुर्यात्। तद्दर्शनं कुर्वन् भगवतः दण्डवत् प्रणाममपि कुर्यात् अथवा चरणग्रहणपुरस्सरं प्रणामं कुर्यात्। तदानीं पुण्डरीकाक्षमन्त्रस्य उच्चारणं। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्तेस्तु हृषीकेश महापुरुषपूर्वजा इत्येवं रूपेण योऽयं श्लोकः वर्तते तत्कृते जितन्तामन्त्रः इति नाम। पुण्डरीकाक्षमन्त्रः इति। जितन्ते इति आरम्भो भवति अस्य स्तोत्रस्य, अतः जितन्तास्तोत्रम् इति नाम। जितं ते, ते जितं भवतु, त्वदीयं सर्वं जितं भवतु इत्यर्थः। तत्कृते जयः भवतु। यथा इदानीन्तने लौकिके काले भाषायां जय हो इति वदन्ति खलु, तद्वदेव जितन्ते इत्यर्थः। हे पुण्डरीकाक्षा इति सम्बोधनं, विश्वभावना इति सम्बोधनं, ऋषिकेश ऋषिकाणाम् इन्द्रियाणाम् ईशा, महापुरुष पूर्वजा आदिकारणभूता इत्यर्थः। सः आदिपुरुषः। अतः तं सम्बोध्य तत्कृते त्वत्कृते जयो भवतु इति मङ्गलाशासनं करोति इत्यर्थः। अयं तु मन्त्ररूपः, अतः जितन्ता मन्त्रः पुण्डरीकाक्षमन्त्रः इत्येवं रूपेण उच्यते। एतत् जितन्तास्तोत्रमपि पञ्चविधं जितन्तास्तोत्रं वर्तते। पञ्चविधं जितन्तास्तोत्रमपि अत्यन्तम् उत्कृष्टं, परमोत्कृष्टं। तादृशजितन्तास्तोत्रस्य कृते पौराणिकं पुरुषसूक्तम् इत्येव नाम। वेदे पुरुषसूक्तस्य कृते यावत् प्राधान्यं स्थानं प्रामुख्यं च वर्तते, तावत् प्रामुख्यं स्थानं जितन्तास्तोत्रस्य कृते। अतः सर्वत्रापि मन्दिरेषु पूजादि परिपूर्तिः अपि जितन्तास्तोत्रेणैव भवति। भगवतः दिव्यमङ्गलविग्रहविशिष्टस्य तस्य मङ्गलाशासनं भवेत् खलु, तत्करोति। एवञ्च स्वस्य आकिञ्चन्यम् अनन्यगतित्वं च परमपुरुषस्य सविधे निवेदयति। तत्तादृशः अयम् अत्यन्तम् उत्कृष्टः स्तोत्रग्रन्थः। एकरीत्या तु एकवारं पञ्चानामपि जितन्तास्तोत्राणां तु अध्ययनं तु कर्तव्यमेव। बहुत्र तत्र तत्र मन्दिरादिषु दिव्यदेशादिषु भिन्न भिन्न जितन्तस्तोत्राणाम् अनुसन्धानमपि वर्तते, परन्तु कुत्रचित् पञ्चानामपि जितन्तास्तोत्राणाम् अनुसन्धानमपि वर्तते। एवञ्च अत्यन्तम् उत्कृष्टरूपेण विद्यमानस्य पञ्चविध पुरुषसूक्तस्य अनुसन्धानम् इति वक्तुं शक्यते। एतादृशम् इदं जितन्तास्तोत्रम् अतः प्रविश्य भगवतः चरणनलिनग्रहणपूर्वकं पुण्डरीकाक्षविद्यया प्रणामं कुर्यात्। पुण्डरीकाक्षविद्यया देवं प्रणमेत्। ततः दीपप्रज्वालनं, दीपमन्त्रः ओम तेजसे फट् इति, अथवा रान्नवः पराय इत्यादि रूपेण यदा याति तन्मन्त्रेणापि वक्तुं शक्यते।
अथवा अग्नेनय इत्यादि वेदमन्त्रेणापि दीपप्रज्वालनं कर्तुं शक्नोति। परन्तु दीपप्रज्वालनं कुर्वीत नेत्रमन्त्रेण दीपान् प्रज्वाल्य, दीपान् इत्युक्तत्वात् बहु दीप आधिक्यं भवेत्। यतोहि गर्भगृहे दीपादेव परमपुरुषस्य दर्शनम्। इदानीन्तने काले तु एलेक्ट्रिक् लैट् आगतम्, प्राचीने काले एव नासीत्। अद्यापि बहुत्र गर्भगृहे एलेक्ट्रिक् लैट् न भवति। तैलदीपेनैव घृतदीपेनैव विशेषतः परमपुरुषस्य दर्शनम्। यथा तिरुपतौ बालाजी मन्दिरे सद्यावधि अन्तः गर्भगृहे एलेक्ट्रिक् लैट् नास्ति, तत्र प्रवेशः न दीयते। तत्र प्रज्वालितदीपप्रकाशेनैव परमपुरुषस्य दर्शनम्। अतः एकेन दीपेन न भवति, अतः दीपान् प्रज्वाल्य इति बहुवचनप्रयोगः। निर्माल्यं विसृज्य, निर्मालस्य विसर्जनं भवेत्। ह्यः रात्रौ शयनोत्सवार्थं भगवते अर्पितं मालादिकं निस्सरेत्। निष्कासितं निष्कासितां तां मालां विश्वक्सेन प्रभृतिभ्यः धारयेत्। यतोहि एते विष्णुपार्षदाः प्रमुखाः, विष्णोः नारायणस्य सेनापतिरूपेण विद्यमानः। अतः तत्कृते तु तत्र परमात्मनः प्रसादे अधिकारोऽपि भवति। अतः आधिकारिकरूपेण अपि सेनापतेः सन्निधिं विश्वक्सेनस्य सन्निधिं तत् मालादिकं प्रापयेत्। अनन्तरं तस्मात् यत्र क्वापि अन्यत्र आಳ್वार् आचार्याणां कृते स्वीकृत्य उपादाय अर्पणादिकं भवति चेत् न क्लेशः। परन्तु निर्माल्यं विसृज्य एतेभ्यः अर्पयेत्। निर्माल्यस्य विसर्जनम्। अतः तदग्रे एव उक्तं विश्वक्सेनाय दद्यात्। विश्वक्सेनाय चेत् विश्वक्सेन प्रभृतिभ्यः सर्वेभ्यः विष्णुपार्षदेभ्यः आचार्येभ्यः दिव्यसूरिभ्यः इत्यर्थः। ततः स्थानशुद्धिः, गर्भगृहस्य शुद्धिः। स्थानं किं? परमात्मनः वितानं सिंहासनं, गर्भगृहस्य भूमिः, गर्भगृहस्य भित्तिः दिवाल्, एवं गर्भगृहे परमात्मनः परमपुरुषस्य वेदिका, एवञ्च वेदिकायाः परितः अपि। नाम भगवन् मण्टपस्य पूर्णरूपेण शुद्धीकरणं कुर्यात् इत्यर्थः। तदेव स्थानशुद्धिः। वितानम् इत्येवं रूपेण भगवन् मण्टपस्य उपरिष्टात् छत्ररूपेण भवति, तत् वितानं वस्त्रेण निर्मितं। विभिन्न चक्रादिभिः शङ्खचक्रादिभिः तत् पूर्णरूपेण पूरितम्। इतोपि शास्त्रीयक्रमेण वक्तव्यं चेत् चक्राब्जमण्डल चित्रितं तत् वितानम्। एवमपि कुर्वन्ति, वितानस्य मध्यभागे चक्राब्जमण्डलस्य वस्त्रम् एकं पूर्णरूपेण सम्पाद्य प्रतिष्ठादिकं कृत्वा रक्षारूपेण तद् विताने योजयन्ति अन्तः। अतः तस्य वितानस्यापि प्रत्यहं पूजापि भवति, लघु आराधनमपि भवति।
अतः तद्वितानं यस्य कस्यापि हस्तेपि न यच्छन्ति। ये परं दीक्षिताः अधिकृत अधिकारिणः अर्चक परिचारक प्रभृतयः ते एव तस्य बन्धनादिकमपि कुर्वन्ति, निस्सरणादिकमपि कुर्वन्ति, अन्यत्र योजयन्ति सर्वत्रापि। इतोपि अन्यक्रमेण वक्तव्यं चेत् वितानं विना भगवान् कुत्रापि न गच्छत्येव। तत्रापि विताने सर्वत्रापि एतद् भवेत्। विताने यदा एतस्य योजनं भवति तदानीमेव वितानस्य अधस्तात् परमात्मनः परमपुरुषस्य शोभायात्रा भवति। यत्र क्वापि उत्सवादिषु मण्टपादिषु भगवान् अवतरति, दिव्यमंगल विग्रहस्य अवतरणं कारयन्ति, तत्र अर्चनादिकं व्यवस्थापयन्ति, तत्पूर्वं तत्र वितान योजनं भवेत्। तद्वितानं चक्राब्जमण्डलादि गर्भितं वितानम्। अतः एते एव भगवत्पार्षदाः तस्य बन्धनादिकं कृत्वा योजयन्ति। तत्तादृशः क्रमः पूर्वतने कालेपि आसीत्, अद्यापि बहुत्र सः क्रमः अनुस्रियमाणः अपि वर्तते। एतादृशं तद्वितानम्। अतः तस्यापि शुद्धीकरणं वारं वारं भवेत्। पवित्रता शुद्धीकरणेन विना नायाति। गर्भगेहम् अत्यन्तं परमं पवित्रं स्थानं। तत्र शुद्धीकरणं तु आदिमम्। अतः स्थानशुद्धिः। भित्तिः, वितानं, शङ्खचक्रादिकं, मण्टपः, भूमिः सर्वोऽपि शुद्धः भवेत्, क्लीन्। इदानीन्तने काले बहुत्र गर्भगृहादिषु शुद्धीकरणस्य विषये अर्चकाः परिचारकाः वा जाग्रताः एव न भवन्ति। तत्तु सर्वथा अक्षम्यः अपराधः। यतोहि सर्वप्रथमः कार्यः सः। शुद्धीकरणं नास्ति चेत् दैवी भावः एव न जागर्ति। परमात्मनः दिव्यमंगल विग्रहे सान्निध्यमपि न भवति। सान्निध्यमेव न भवति चेत् तत्र आराधनं कथं भवति, कस्य भवति? अतः आराधनार्थं भगवत् सान्निध्यम् अपेक्षितं। भगवत् सान्निध्यं तु शुद्धे एव स्थले भवति, अशुद्धे सर्वथा न। अतः अशुद्धि संस्पर्शः एव यथा न भवेत् तथा अर्चकेन भाव्यम्, आराधकेन भाव्यम्। अतः एतत् सर्वमपि शुद्धं कुर्यात्। वेदिकां परितश्च, वेदिकायाः मण्टपस्य परितः अपि शुद्धीकरणं कुर्यात्। तत्र शुद्धीकरणम् आगतम्। अतः शुद्धिमन्त्रः एकः भवति। तन्मन्त्रमपि अत्र सस्वरं मुद्रितं वर्तते। तस्य अभ्यासः कार्यः। शुचिवो हव्यामरुतः शुचीनागं शुचिगुं हिनोम्यध्वरगुं शुचिभ्यः ऋतेन सत्यमृतसापायज्ञायन् शुचयः पावकाः अग्निश्युचिव्रततमश्युचिर्विप्रश्युचिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तथा
तव शुक्राभ्राजन्त ईरते तभज्योतिगुष्यर्चयः इति मंत्रेण गन्धोदकेन मार्जयित्वा श्रुतिः शुद्धीकरणं केवलं धूलि विनिर्मोकः इत्येव न भवेत्, जलेन मार्जनमपि भवेत्। कीदृशेन जलेन? सुगन्धपूरितेन गन्धोदकेन, चन्दनाक्तेन तीर्थेन। अतः चन्दनं तु अत्यन्तं सुगन्धद्रव्यं, शैत्यमपि आपादयति। अतः तत्तादृशमेव तीर्थं भवेत्, तेन तत्र मार्जनं भवेत्। गन्धोदकेन मार्जयित्वा प्रथमशुद्धिः स्थानशुद्धिः, ततश्च पात्रशुद्धिः। भगवत्पात्राणि परिशुद्धानि भवेयुः। कुत्रापि भगवत्पात्रे मालिन्यं न भवेत्, मलिनता न भवेत्। अशुद्धं पात्रम् उपादाय आराधनादिकं कर्तुं नार्हति। अन्यथा ह्यस्तनम् अथवा प्रातःकालीनमेव पात्रम् उपयुज्य आराधनं पुनः मध्याह्नेऽपि कुर्यात्, एवं तु न कर्तव्यम्। तत्पात्रादिकं सर्वमपि उच्छिष्टान्नपूरितं भवति। तत्पात्रादिकं सर्वमपि उच्छिष्टतीर्थादिविशिष्टं भवति, तद् भगवते न अर्पयेत्। अतः शुद्धं जलम् उपयुज्य भवेत्। तत्पात्रमपि पूर्णरूपेण, हिंदी भाषायां वदन्ति खलु चकाचक इत्येवं रूपेण भवेत्, फाळफल्यभूयिष्ठं भवेत्। अतः बहुत्र राजतं स्वर्णं वा पात्रादिकम् उपयुज्य कुर्वन्ति। स्वर्णमयपात्रं तु इदानीन्तने काले नहि सुलभः। अतः राजतं पात्रम् उपादाय कुर्वन्ति। तस्य प्रक्षालनादिकं तु अल्पेनैव कालेन भवति, अधिकः समयः नापेक्षितो भवति, शीघ्रं तत् शुद्धं भवति। अतः तत्तादृशमेव पात्रादिकम् उपयुज्य आराधनं कुर्वीत। अतः तत्पूर्वं पात्रादीनां शुद्धिर्भवेत्। अतः पात्राणि च संशोध्य प्रतिदिनं पात्राणां प्रक्षालनं भवेदेव। पूर्वदिनस्य तीर्थादिभिः मिश्रितं न भवेत्, अतः शुद्धं भवेत्। गृहेऽपि सर्वत्रापि प्रत्यहं मन्दिरस्य पात्रादिकं विशोध्य यच्छन्ति, अनन्तरमेव आराधनस्य आरम्भं कुर्वन्ति। ततश्च बिम्बशुद्धिः। ततो बिम्बात् तच्छंयोरिति मन्त्रेण शुद्धोदकेन शोधयित्वा अथ शुद्धवस्त्रेण शोधयित्वा बिम्बानामपि शुद्धिः भवेत्। शुद्धवस्त्रेण शोधनं भवेत्। तच्छंयोः रावणीमहे इत्यादयः मन्त्रः।
इत्यादि मन्त्रस्य उच्चारणपुरस्सरं कुर्वीत। तत्र शुद्धवस्त्रेण मूलमूर्तेः उत्सवमूर्तेश्च शोधनं करोति, परन्तु शयनमूर्तिः तत्र शयानः अस्ति। कदाचित् समयस्य अपेक्षा अस्ति चेत् किञ्चिदिव समयः देयः, यत्र सः अभ्यस्य तत् कर्तुं शक्नोति। परन्तु बिम्बानां मूलमूर्तीनां मूर्त्यादीनां शोधनं भवेत्। तत् प्रत्यहं कुर्वीत, प्रतिदिनं कुर्वीत। परन्तु शयनभेदः शयने वर्तते, तस्य उत्थापनं कुर्वीत। तस्य उत्थापनं कथं कर्तव्यम्? अधोक्तैः श्लोकैः भगवन्तं स्तवमानः एव तत् कर्तुमर्हति। शयनस्थं नारायणम् उत्थाप्य प्रबोध्य स्तोत्रैः प्रबोध्य स्तुतिभिः प्रबोध्य। स्तुतिः इत्यायाति अचः, स्तुतिवचनमपि अपेक्षितम्। अतः पाञ्चरात्रोक्तमेव श्रुतिवचनं दर्शयति। प्रबुद्धत्वं जगन्नाथ प्रबुद्ध परमेश्वर प्रबुद्ध पुण्डरीकाक्षा भक्तानाम् अनुकंपया। हे जगन्नाथ त्वं प्रबुद्धा, हे महेश्वर परमेश्वर पुण्डरीकाक्षा त्वं प्रबुद्धा। प्रबुद्ध पुण्डरीकाक्ष भक्तानाम् अनुकंपया। त्वयि प्रबुद्धे देवेश भक्तानां कृते अनुकंपा विशेषं दर्शयितुम्, अनुकंपा विशेषेण स्वां दर्शयितुम् अत्र आगच्छ, उत्थितो भव। त्वयि प्रबुद्धे देवेश तवाग्रे परमेश्वर लौकिकानीह कार्याणि तानि निर्वर्तयाम्यहम्। लौकिकानि सर्वाण्यपि कार्याणि अहं निर्वर्तयामि। तव प्रबोधः तत्कृतेपि अपेक्षितः। लौकिकानीह कार्याणि तानि निर्वर्तयाम्यहम्। अग्रतः सर्वयज्ञानां त्वं प्रभुर्नाम तत्सदा। सर्वयज्ञानां त्वं प्रभुः। नामतः सदा त्वं प्रभुः। नापरेषु जगन्नाथ पूजितेष्वपि दृश्यते। पूजितेषु सुरेष्वपि। त्वं नामतः अपि अस्माकं सर्वेषां प्रभुः, सर्वयज्ञानामपि प्रभुः।
पुनश्चित्तेषु सुरेष्वपि नायरेषु जगन्नाथः मयि यज्ञसमाप्ति स्यात् त्वयि सन्तर्पिते नरे त्वया सन्तर्पिते अनले सर्वे देवाः अनुकूलमुखाः तथाग्निः त्वन्मुखे कृतः पश्यन्तु सर्वे देवा अनलमुखाः अग्निः देवाः सर्वेपि अनलमुखाः अनलं मुखं येषां ते अनलमुखाः अग्निमुखाः अग्निमुखा वै देवाः देवाः अग्निमेव मुख्यरूपेण उपादाय सेवादिकम् अङ्गीकुर्वन्ति अतः अग्निमुखाः देवाः सर्वे अनलमुखाः देवाः तथा अग्निः त्वन्मुखे कृतः तथा अग्निः अपि त्वन्मुखे कृतः तथा अग्निस्त्वन्मुखे कृतः ब्रह्मा स्वयं ब्रह्मलोके स्वर्गे स्वर्गनिवासिनः सात्विका मानुषे लोके नागाद्याश्च रसातले चतुर्मुख ब्रह्मा ब्रह्मलोके स्वर्गनिवासिनः स्वर्गे अपि सात्विकाः मानुषे लोके नागाद्याश्च रसातले रसातले विद्यमानाः नागाद्याः सात्विकादयः नागाद्याः एते सर्वेपि निरीक्षायां वर्तन्ते ब्रह्मा स्वयं ब्रह्मलोके स्वर्गे स्वर्गनिवासिनः स्वयं ब्रह्मलोके नाम सत्यलोके स्वर्गनिवासिनः अपि सर्वे इन्द्रादयः त्वां हि प्रबोधयन्ति सर्वेपि तवैव प्रबोधनं कारयन्ति स्वयं प्रबोधनं कारयित्वा स्वस्य अर्थं साधयन्ति स्वप्रयोजनं साधयन्ति त्वां बोधयित्वा एते स्वार्थसंसिद्धये सदा भवन्ति अतः त्वं योगमुद्रां परित्यज्य बहिरागच्छ त्यज योगमयीं निद्रां त्वं कृपया स्वीयां योगमयीं निद्रां परित्यज पूर्णरूपेण परित्यज अस्मदुह उपरि अनुग्रहं करोतु इति उदरीकृत्य प्रार्थनां करोति कृपां कुरु इत्यादि स्तोत्रैः प्रबोध्य एतत् एषः स्तोत्रविशेषः भगवदुत्थापनार्थं तदानीम् अन्यान्य सुप्रभातादीनां सुप्रभातस्तोत्रादीनामपि उच्चारणं कर्तुमर्हति प्रार्थनारूपेण त्यज योगमयीं निद्रां कृपां कुरु सनातना अस्मदुपरि कृपाविशेषं दर्शय ये परम इमे वर्तन्ते
त्यज योगमयी निद्रां कृपां कुरु सनातन इत्यादि स्तोत्रैः प्रबोध्य शयनात् भगवन्तम् उत्थाप्य, शयनमूर्तिः शयने वर्तते अतः तम् उत्थाप्य भद्रासने उपवेशनं कारयेत्। शयनभेदस्थ अनिरुद्धशक्तिम् ॐ नमो नारायणाय इति महादेवे नारायणाय इति यथा अवस्थितमृत् वासनायामपि शयनभेदस्थम् अनिरुद्धशक्तिम् ॐ नमो नारायणाय इति यथास्थानमुद्वासयामि इति कर्मभेदद्वारा मूलभेदे नियोज्य। अतः शयनादुत्थाप्य शयनस्थां शक्तिं मूलभेदे योजयेत्। मूलभेदे योजनं कथं कर्तव्यं? मध्ये एकः बेरविशेषः विग्रहविशेषः भवति, स एव विशेषः उत्सवविशेषविग्रहः इत्येवं रूपेण लोके उच्यमानः भवति। तमेव शास्त्रे कर्मभेदः इत्येवं रूपेण वदन्ति। कर्मभेदद्वारा मूलसिद्धान्ते तत्र नियोजयेत्। क्षम्यतां, कर्मभेदद्वारा परमपुरुषस्य मूलभेदे मूलविग्रहे नियोजयेत्, प्रधानविग्रहे इत्यर्थः। तत्र मन्त्रः अष्टाक्षरी मन्त्रः। भगवन्तं तत्र नियोजयामि। ततः यवनिकामपसार्य, झटिति यवनिकायाः अपसरणम् एवञ्च आरार्तिक्यं, मङ्गलारार्तिक्यं। तदानीं तु भगवतः सम्मुखे गोपृष्ठदर्शनं भवेत्। भगवतः सम्मुखे अश्वः, अश्वमुखम्, एवञ्च भगवतः सम्मुखे गजमुखं भवेत्। गजस्य मुखम्, अतः गजः भवेत् इत्यर्थः। गोपृष्ठ, अश्ववक्त्र, गजानन, कन्या, नीलकेश दर्पणादिकं, नीलकेश इत्युक्ते चामरं, दर्पणादिकं प्रदर्शयेत्। हरये नीराजनं दद्यात्, भगवन्तं तत्र स्तोत्रैः कीर्तयेत्। इदन्तः स्तोत्रमपि भवितुमर्हति। अतः पञ्चविधं स्तोत्रमपि आयाति चेत् एकैकस्मिन् समये एकैकस्य स्तोत्रस्य अनुसन्धानमपि भवितुमर्हति। तत् पञ्चविधमपि स्तोत्रं यथाक्रमम् अस्माकं परम्परायामपि सर्वत्रापि परिरक्षितमित्येव भवति। अतः दितन्तादिस्तोत्रैः इत्युक्तम्। अन्यदपि किमपि स्तोत्रादिकं सुप्रभातस्तोत्रादिकमपि भवितुमर्हति। स्तोत्रैः भगवन्तं कीर्तयेत् नाम प्रातः इत्यर्थः, मङ्गलादर्शनसमये इति तात्पर्यम्। एवं तत्र भगवतः परम